येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। मुनित्रयं नमस्कृत्य तदुक्तेः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। किं क्षेपे इति सूत्रं वयमद्य पठामः। किं क्षेपे इति द्विपदं सूत्रं। किम् इति अव्ययं, कुत्सितः इत्यस्मिन् अर्थे किम् इति अव्ययं वर्तते। अत्र किम् इति प्रश्ने अर्थेन किम् इति कुत्सितः इत्यस्मिन् अर्थे अव्ययं वर्तते। क्षेपे इति क्षेप इति शब्दस्य सप्तमी विभक्ति एकवचनं। क्षेपो नाम निन्दा। सः सुपा इति सूत्रमनुवर्तते। विभाषा इति तत्पुरुषः इति च अधिक्रियते। पूर्वकालिक इत्यादि समानाधिकरणेन इति सूत्रा समानाधिकरणेन इति अनुवर्तते। एवञ्च किं क्षेपे इति सूत्रस्य अर्थः क्षेपे निन्दायां गम्ये, निन्दायां गम्यमानायां किम् इति अव्ययं समानाधिकरणेन वासमस्यते स तत्पुरुषः इति। किं राजा इति उदाहरणं। कुत्सितः राजा इति अश्वपदविग्रहः। यतोहि अयं निन्दायाम् अयं समासः भवति, अतः नित्यसमासत्वात् स्वपदविग्रहः नास्ति। किं पदस्थाने कुत्सित इति पदं ज्ञेयं। वाक्येन निन्दा अनवगमेन स्वपदलौकिकविग्रहाभावः। कुत्सितः राजा इति लौकिकविग्रहवाक्यं। किं सु राजन् सु इति अलौकिकविग्रहवाक्यं। किं सु राजन् सु इति स्थिते किं क्षेपे इति सूत्रेण अत्र समासः। किं सु राजन्सु इति स्थिते अलौकिकविग्रहवाक्येव राजास्सखिभ्यश्टच् इति सूत्रेण अयं तत्पुरुषसमासः इति कृत्वा समासान्तः अत्र टच् प्रत्ययः प्राप्तः। टच् प्रत्यये प्राप्ते किमः क्षेपे इति एकं सूत्रमस्ति। तेन समासान्तः टच् प्रत्ययः निषिध्यते, अतः अत्र टच् न भवति। ततः सुपोधातुप्रातिपदिकयोः इति सुपहलुकि किं राजन् इति रूपम्। इदानीं किम् इति मकारस्य मूनुस्वारः मान्तस्य पदस्य अनुस्वारः स्यात् हलि इति अनुस्वारे किं राजन् इति जाते। इदानीं कृत्तद्धितसमासाश्च इत्यनेन विशिष्टात् प्रातिपदिकसंज्ञायां सुबुत्पत्तौ किं राजन् सु इति जाते। सुबन्तप्रक्रियायां सु इत्यस्य सुडनपुंसकस्य इत्यनेन सर्वनामस्थानसंज्ञा वर्तते। किं राजन् इति नान्तम्, अतः सर्वनामस्थाने च सम्बुद्धौ इत्यनेन नान्तस्य उपदायः दीर्घे किं राजान् सु इति जातं। सु इत्यस्य हल्ङ्याभ्यो दीर्घा सुतिसपृक्तं हल् इत्यनेन सुलोपे। नलोपः प्रातिपदिकान्तस्य नलोपे सर्वनामस्थाने च सम्बुद्धौ इत्यनेन पूर्वमेव दीर्घे किं राजा इति रूपं सिद्ध्यति। यद्यपि सम्पद्वान् अस्ति, तथापि अत्र निन्दा कथं गम्यते इति चेत् राज्ञः प्रधानं कार्यमस्ति जनानां रक्षणं। तादृशजनानां रक्षणं तेन न क्रियते, अतः अनेन वाक्येन निन्दा अवगम्यते। अतः किं राजा इति। यद्यपि सम्पद्वान् सः, तथापि जनानां रक्षणं न करोति इति निन्दा। अग्रे पोटा युवतिस्तोककतिपय घृष्टिधेनुवशावेहद्बष्कैणी प्रवक्तृश्रोत्रियाध्यापकधूर्तेर्जातिः इति सूत्रम्। पोटा युवतिस्तोककतिपय घृष्टिधेनुवशावेहद्बष्कैणी प्रवक्तृश्रोत्रियाध्यापकधूर्तैः जातिः इति पदच्छेदः द्विपदं सूत्रम्। पोटा युवतिस्तोककतिपय घृष्टिधेनुवशावेहद्बष्कैणी प्रवक्तृश्रोत्रियाध्यापकधूर्तैः इति तृतीया बहुवचनं। जातिः इति प्रथमा एकवचनं। पोटा च युवतिश्च स्तोकश्च कतिपयश्च घृष्टिश्च धेनुश्च वशा च वेहच्च बष्कयणी च, अत्र ब इति लुप्तः, बष्कयणी च प्रवक्ता च श्रोत्रियश्च अध्यापकश्च धूर्तश्च इति चार्थे द्वन्द्वः सूत्रेण इतरेतरयोगद्वन्द्वसमासः। पोटा युवतिस्तोककतिपय घृष्टिधेनुवशावेहद्बष्कैणी प्रवक्तृश्रोत्रियाध्यापकधूर्तैः इति। तैः धूर्तैः
सहसुपा विभाषा तत्पुरुषः इति अधिक्रियते समानाधिकरणेन इति च अनुवर्तते। एवञ्च अस्य सूत्रस्य अर्थः पोटादिभिः समानाधिकरणैः जातिवाचकं समस्यते सः तत्पुरुषः इति। अत्र जातिवाचकस्य पूर्वनिपातनियमार्थम् इदं सूत्रम्, अन्यथा विशेषणं विशेषेण बहुलम् इति सूत्रेणैव समासः सिद्ध्यति स्म। उदाहरणानि इभपोटा इभयुवतिः अग्निस्तोकः उदश्वित् कतिपयं गोगृष्टिः गोधेनुः गोवशा गोवेहत गोबष्केणे कठप्रवक्ता कठश्रोत्रियः कठाध्यापकः कठधूर्तः इति। त्रयोदश उदाहरणानि अत्र सन्ति। इदानीम् इभपोटा इति रूपं साधनीयं। तत्र इभा च असौ पोटा च अथवा पोटा च असौ इभी च इति लौकिकविग्रहवाक्यं। पोटा च असौ इभी च, इभी इति स्त्रीलिङ्गे वर्तते, समानाधिकरणसमासः अत्र अस्ति। अतः इभी इत्यस्य इभी इति जातिवाचकः, तत् सूत्रे प्रथमाविभक्त्यन्तेन निर्दिष्टं जातिः इति, अतः तद्वाचकं पदम् इभी इति। अतः तस्य उपसर्जनसंज्ञा पूर्वनिपातः इभी पोटा इति स्थिते इदानीम् इभी इत्यस्य किञ्चित् कार्यं वक्तव्यमस्ति। अतः समानाधिकरणसमासस्य तत्पुरुषसंज्ञाविधायकं सूत्रमाह तत्पुरुषसमानाधिकरणः कर्मधारयः इति। तत्पुरुषः समानाधिकरणः कर्मधारयः इति पदच्छेदः त्रिपदं सूत्रं। तत्पुरुषः इति प्रथमा विभक्ति एकवचनं तत्पुरुष इति शब्दस्य, समानाधिकरणः इति समानाधिकरण इति शब्दस्य प्रथमा विभक्ति एकवचनं, कर्मधारयः इति संज्ञापदं कर्मधारय इत्यस्य प्रथमा विभक्ति एकवचनं। समानाधिकरणम् इत्यत्र समानं नाम एकम्, अधिकरणं नाम वाच्यं, समानम् एकम् अधिकरणं वाच्यं, ययोः पदयोः ते समानाधिकरणे पदे, ते समानाधिकरणे पदे अस्य स्तः इति समानाधिकरणः। मत्वर्थीयः अर्ष आदिभ्योच् इति अच् प्रत्ययः समानाधिकरणः इति शब्दः। नाम पदद्वयमपि समानविभक्तौ समानवचने समानलिङ्गे अस्ति चेत् तदानीं तत्पदद्वयं समानाधिकरणे अस्ति इति उच्यते। एवञ्च सूत्रार्थः समानाधिकरणानेकपदावयवकः तत्पुरुषः कर्मधारयसंज्ञकः भवति। समानाधिकरणानेकपदावयवः तत्पुरुषः कर्मधारयसंज्ञकः भवति इति सूत्रार्थः फलति। अस्तु, इदानीं समानाधिकरणस्य तत्पुरुषसंज्ञायाम् इभी पोटा इति अस्ति। इभी पोटा इत्यवस्थायाम् इभी इति शब्दस्य स्त्रीवाचकशब्दस्य एवं पोटा इति स्त्रीवाचकशब्दस्य लिङ्गविभक्तिवचनता समाना वर्तते। अतः तत्पुरुषसमानाधिकरणः कर्मधारयः इत्यनेन तस्य कर्मधारयसंज्ञायां पुंवत्कर्मधारयजातीयदेशीयेषु इति एकं सूत्रं। पुंवत् कर्मधारयजातीयदेशीयेषु इति द्विपदं सूत्रं। पुंवत् इति अव्ययं पदं, कर्मधारयजातीयदेशीयेषु इति सप्तमी विभक्ति एकवचनं। कर्मधारयजातीयदेशीयेषु इत्यत्र कर्मधारयश्च जातीयश्च देशीयश्च इति चार्थे द्वन्द्वः इति सूत्रेण इतरेतरयोगद्वन्द्वसमासः। कर्मधारयजातीयदेशीयाः तेषु कर्मधारयजातीयदेशीयेषु इति। यद्यपि कर्मधारयजातीयदेशीय इति प्रातिपदिकात् सप्तमी विभक्तिः विहिता, तत्र एकैव सप्तमी विभक्तिः वर्तते, अतः एकापि सप्तमी विषयभेदात् भिद्यते इति उच्यते। कर्मधारयविषये एषा अधिकरणसप्तमी, एवं जातीयदेशीयविषये परसप्तमी। एवञ्च कर्मधारये समासे
जातीयदेशीययोश्च प्रत्यययोः परयोः इति। जातीयः इति प्रत्ययः एवं देशीयः ईषदसमाप्तौ कल्पब्देशीय देशीयरः इति सूत्रेण देशीयर प्रत्ययः विधीयते। प्रकारवचने जातीयर् इति सूत्रेण जातीयर् प्रत्ययः विधीयते। तादृश जातीयर् प्रत्ययपरे देशीयर् प्रत्ययपरे च पूर्वपदस्य पुमद्भावः अनेन सूत्रेण विधीयते। अस्तु, तदग्रे पश्यामः। स्त्रियाः पुंवद्भाषितपुंस्कादनुङ् समानाधिकरणे स्त्रियाम् अपूरणे प्रियादिषु इति सूत्रात् स्त्रियाः पुंवत् भाषितपुंस्कादनुङ् इति अनुवर्तते। अत्र पुंवत् भाषितपुंस्कः कः, पुंवद्भावो नाम कः इत्यादिकं तत् प्रधानसूत्रं यत्र आगच्छति तत्र पश्यामः। प्रकृते यावदपेक्षितं तावत् सति सन्दर्भे अहं कथयिष्यामि। एवञ्च अस्य सूत्रस्य अर्थः कर्मधारये जातीयदेशीययोश्च परतः भाषितपुंस्कात् परः ऊङ् अभावः यस्मिन् तथा भूतं पूर्वं पुंवत् इति। कर्मधारये समासे जातीयदेशीययोश्च परतः, जातीयदेशीय इति प्रत्यये परे भाषितपुंस्कात् परः, भाषितः पुमान् येन एक एव शब्दः त्रिषु लिंगेषु अथवा द्वयोः लिंगयोः पुल्लिंगे स्त्रीलिंगे अस्ति चेत् सः शब्दः भाषितपुंस्कः इति उच्यते। पुनरेकवारं कथयामि। एकः एव शब्दः एकस्मिन्नेव अर्थे त्रिषु लिंगेषु अथवा पुल्लिंगे स्त्रीलिंगे अस्ति चेत् सः शब्दः भाषितपुंस्कः इति कथ्यते। तस्मात् परे ऊङ् इति स्त्री प्रत्ययः, तादृश ऊङ् प्रत्ययः न भवेत्। तथा अस्ति चेत् पूर्वशब्दः पुंवत्, पुल्लिंगे यथा रूपं भवति तथा रूपं लभते इति रूपातिदेशविधायकम् इदं सूत्रम्। पुंवत्कर्मधारयेति पूरणी प्रियादिषु अप्राप्तः, पूर्वणि इति जातं, पूरणी प्रियादिषु अप्राप्तः पुंवद्भावः कर्मधारयादौ प्रतिप्रसूयते। उदाहरणे स्पष्टं भविष्यति। पूरणी प्रियादिषु अप्राप्तः पुंवद्भावः कर्मधारयादौ प्रतिप्रसूयते। पूरणी प्रियादिषु इत्यनेन स्त्रियाः पुंवद्भाषितपुंस्कादनुङ् समानाधिकरणे स्त्रियाम् अपूरणी प्रियादिषु, अपूरणी प्रियादिषु इति सूत्रे विद्यमानम् अपूरणी प्रियादिषु इति पदं गृह्यते। तत्र अपूरणी प्रियादिषु पुंवद्भावः तेन सूत्रेण निषिध्यते, किन्तु कर्मधारये पूरणी प्रियादिषु अपि पुंवद्भावः भवति। पूरण्याः उदाहरणं तावत् महानवमी इति। नवानां पूरणः अथवा पूरणी, नवानां पूरणी नवमी। नवन् इति शब्दस्य नान्तादसंख्यादेर् मठ्, तस्य पूरणे डट् इति डट्, तस्य नान्तादसंख्यादेर् मठ् इति मडागमः। नवन् डट्, नवन् मट् डट्, नवन् मु आ नलोपः, नव मु आ नवम। अयं डट् टित् टित्वा टिड्डाण इत्यनेन ङीपि नवमी इति। महती चासौ नवमी च इति विग्रहे अत्र कर्मधारयसमासः वर्तते। महती चासौ नवमी च इति। महती इति महत् शब्दः भाषितपुंस्कः। पुल्लिंगे महान्, स्त्रीलिंगे महती, नपुंसकलिंगे महत्, अतः अयं भाषितपुंस्कः। तादृश भाषितपुंस्कस्य पुंवद्भावः भवति। महत् नवमी इति जातं। महत् इति तकारस्य आन्महतस्समानाधिकरणजातीययोः इति सूत्रेण आत्वं मह आ सवर्णदीर्घः महानवमी। एवमेव कृष्णचतुर्दशी, कृष्णा च असौ चतुर्दशी च इति लौकिकविग्रहवाक्यं। कर्मधारयसमासः। कृष्ण चतुर्दशानां पूरणी चतुर्दशी, तस्य पूरणे डट् इति डट्, तद्धिता प्रक्रिया तत्र वर्तते। कृष्ण चतुर्दशी इति जातम्। इदानीम् अत्र स्त्रियाः पुंवद्भाषितपुंस्कादनुङ् समानाधिकरणे स्त्रियाम् अपूरणे प्रियादिषु इत्यनेन पुंवद्भावः निषिद्धः, किन्तु पूरणी प्रत्ययान्तस्यापि कर्मधारये
पुमद्भावः भवति इति अनेन सूत्रेण उच्यते। कृष्ण इति शब्दः त्रिषु लिङ्गेषु वर्तते। कृष्ण, कृष्णः, कृष्णम् इति। अयं भाषितपुंस्कः, अतः तत्र पुमद्भावे कृष्णचतुर्दशी इति रूपम्। प्रियायाः उदाहरणं महाप्रिया, महती चासौ प्रिया च इति महाप्रिया इति। तत्र स्त्रियाः पुंवत् इत्यस्य निषेधः नकोपधायाः इति सूत्रेण उच्यते। यदि पूर्वपदस्य अन्ते ककारः उपधायामस्ति, अन्त्यात् पूर्ववर्णस्य उपधा इति संज्ञा विधीयते, तथा अस्ति चेत् तत्र पुंवद्भावः निषिद्धः कर्मधारे बहुव्रीहि समासे। किन्तु बहुव्रीहि समासे निषेधे प्राप्ते पुंवत्कर्मधारय जातीयदेशीयेषु इति सूत्रेण अत्र पुंवद्भावः विधीयते। पाचकी च असौ स्त्री च, पाचकस्त्री इति। पाचकी इति स्त्रीलिङ्गे, पाचकः, पाचकं, पाचकी, पाचिका स्त्रिषु पाचकी त्रिषु लिङ्गेषु अस्ति। अतः अयं पाचकशब्दः भाषितपुंस्कः, अतः पुल्लिङ्गवद्रूपं भवति, पाचकस्त्री इति। एवं द्वितीयं सूत्रं स्त्रियाः पुंवत् इत्यत्र पुंवद्भावे प्राप्ते तत्र संज्ञापूर्वण्यवश्च इत्यनेन पुंवद्भावः निषिध्यते। तत्र पुंवद्भावे निषेधे प्राप्ते कर्मधारये पुंवद्भावः भवतु इत्येतदर्थम् इदं सूत्रम् आरब्धम्। अतः दत्तभार्या, दत्ता च असौ भार्या च, दत्ता भार्या यस्याः सा इति बहुव्रीहिः, दत्ता चासौ भार्या च इति विग्रहे कर्मधारयः। एवञ्च कर्मधारयसमासे अत्र समासः पुंवद्भावः भवतु इत्येतदर्थम् इदं सूत्रम्। दत्तभार्या एवं पञ्चमभार्या पूरणी प्रत्ययस्य, पञ्चानां पूरणी पञ्चमी, पञ्चमी चासु भार्या च पञ्चमभार्या, पञ्चमी भार्या यस्य सः इति चेत् पञ्चमभार्यः इति पञ्चमी भार्यः इति भवति। तत्र स्त्रियाः पुंवद् इत्यनेन पुंवद्भावे प्राप्ते संज्ञापूर्वण्यवश्च इत्यनेन निषिध्यते। किन्तु कर्मधारये अनेन सूत्रेण पुंवद्भावः भवति। वृद्धिनिमित्तस्य च तद्धितस्य रक्तविकारे इति सूत्रान्तरम्। अत्र स्त्रियाः पुंवद् स्रौघ्नभार्या इति, स्रौघ्नी भार्या यस्य सः इति विग्रहे स्रौघ्नी भार्या इति भवति। तत्र स्त्रियाः पुंवद् इत्यनेन पुंवद्भावे प्राप्ते वृद्धिनिमित्तस्य च तद्धितस्य रक्तविकारे इति सूत्रेण पुंवद्भावः निषिध्यते। किन्तु कर्मधारये पुंवद्भावः भवति। पुंवद्भावः भवति चेत् स्रौघ्नभार्या इति रूपम्। एवं स्वाङ्गाच्चेतो मानिनी इति एकं सूत्रमस्ति। सुकेशभार्या, सुकेशी भार्या यस्य सः इति विग्रहे सुकेशी भार्यः इति रूपं सिद्ध्यति। तत्र सुकेशी इति स्त्रियाः पुंवद् इत्यनेन पुंवद्भावे प्राप्ते स्वाङ्गाच्चेतो मानिनी इत्यनेन पुंवद्भावः निषिध्यते बहुव्रीहि समासे। किन्तु कर्मधारय समासे पुंवत्कर्मधारय जातीय इत्यादिना अत्र पुंवद्भावः भवति। पुंवद्भावः भवति चेत् सुकेशभार्या इति। अग्रे जातेश्च इति। ब्राह्मणत्वं जातिः, ब्राह्मणी चासौ भार्या च इति विग्रहे अत्र पुंवद्भावः। ब्राह्मणी भार्या यस्य सः इति विग्रहे तत्र बहुव्रीहि समासः भवति। बहुव्रीहि समासे स्त्रियाः पुंवद्भाषितपुंस्कादित्यादिना सूत्रेण पुंवद्भावः प्राप्तः। जातेश्च इत्यनेन जातिवाचकस्य पुंवद्भावः निषिध्यते बहुव्रीहि समासे। किन्तु तत्पुरुषसमासे समानाधिकरणसमासे तु पुंवत्कर्मधारय इत्यादिना पुंवद्भावः भवति चेत् ब्राह्मणभार्या इति। पञ्चसूत्र्याः प्रतिषिद्धः अत्र पुंवद्भावः विधीयते। एवं पाचकजातीया, पाचकदेशीया, सर्वत्र पाचकी चासौ जातीया च पाचकजातीया, पाचकी चासौ देशीया च पाचकदेशीया इति न। अत्र ईषद् असमाप्ता पाचकी ईषदसमाप्तौ कल्पब्देश्य देशीयरः पाचकदेशीया इति। प्रकारवचने जातीयर् इति जातीयर प्रत्ययः पाचकजातीया सर्वत्र वक्तुं शक्यते। दत्तजातीया, दत्तदेशीया, पञ्चमजातीया, पञ्चमदेशीया, स्रौघ्नजातीया, स्रौघ्नदेशीया,
सुकेशजातीया सुकेशदेशीया, ब्राह्मणजातीया ब्राह्मणदेशीया इति। अग्रे पोटा युवती इति सूत्रस्य उदाहरणं प्रकृते पश्यतो पोटा च असौ इभि च इति लौकिकविग्रहवाक्यं। पोटासु इभिसु इति अलौकिकविग्रहवाक्यं। पोटासु इभिसु इति स्थिते पोटा युवती स्तोक इत्यादिना सूत्रेण अत्र समासः। अत्र इभि इति जातिवाचकं पदं। जातिवाचकं पदं स्त्री प्रत्यय प्रकरणे उक्तम्। आकृतिग्रहणा जातिः लिङ्गानाञ्च न सर्वभाक् सकृदाख्यात निर्ग्राह्या गोत्रञ्च चरणैः सह इति जातिलक्षणमुक्तं। तादृशजातिः अत्र स्वीक्रियते। जातिः इत्युक्ते लोके प्रसिद्धः सः एतज्जातीयः एवम् एतादृशजातिः अत्र न स्वीक्रियते। एतत्तु अवगन्तव्यं। तत्तु स्त्री प्रत्यय प्रकरणे विस्तृततया पठामः। एवञ्च किं जातं पोटा युवती इत्यनेन इभि इति जातिवाचकं पदं तत्समानाधिकरणेन पोटादिभिः सह समस्यते। अथवा पोट इति शब्दः इभि इति जातिवाचकेन सुबन्तेन सह समस्यते। समासे सुपो धातुप्रातिपदिकयोः इत्यनेन सुब्लुकि इभि पोटा इभि इति जाते। इदानीम् अत्र सूत्रे धूर्तैर्जातिः इत्यत्र जातिः इति प्रथमा विभक्त्यन्तेन निर्दिष्टं। तत्प्रकृते इभि इति। अतः तस्य उपसर्जनसंज्ञायाम् उपसर्जनं पूर्वमित्यनेन पूर्वनिपातः इभि पोटा इति जातम्। इदानीं पश्यतु इभि स्त्रीपुंसलक्षणा। इभि पोटा स्त्रीपुंसलक्षणा। इभि इति इभः इति वर्तते, इभम् इति अस्ति, इभि इति अस्ति। अतः एक एव शब्दः एकस्मिन्नेव अर्थे त्रिषु लिङ्गेषु अस्ति इति कृत्वा अयं भाषितपुंस्कः जातः। अतः पुम्मत्कर्मधारय जातीय देशीयेषु इति पुमद्भावः इभ इति भवति। इभ पोटा इति। तदानीम् इभ पोटा इति स्थिते कृत्तद्धितसमासाश्च इति प्रातिपदिकसंज्ञायां विशिष्टात् स्वौजस् इत्यनेन सुप्रत्यये इभ पोटा सु इति जाते। इदानीं परवल्लिङ्गं द्वन्द्वतत्पुरुषयोः इति सूत्रेण समासात् प्राक् परपदस्य यल्लिङ्गमस्ति तल्लिङ्गं विशिष्टात् भवति। पोटा अथवा इभि परपदस्य लिङ्गं स्त्रीलिङ्गमस्ति, अतः विशिष्टादपि स्त्रीलिङ्गे इभ पोटा इति अस्ति। इदानीम् इभ पोटासु इति स्थिते हलिङ्याभ्यो दीर्घात् इत्यनेन सुलोपे इभ पोटा इति। पोटा इत्युक्ते स्त्रीपुंसलक्षणा। यत्र स्त्रीणां चिह्नानि पुरुषाणां चिह्नानि च एकत्र वर्तते सः उच्यते पोटः इति अथवा पोटा इति। पोटा एवमेव अधस्तनानि इतराण्यपि उदाहरणानि द्रष्टव्यानि। इभ युवतिः इति। इभि चास युवतिश्चासौ इभि च इभ युवतिः। एवं स्तोकश्चासौ अग्निश्च अग्निस्तोकः। एवं कतिपयश्चासौ उदश्विच्च उदश्वित् कतिपयम्। गृष्टिश्चासौ गौश्च गोगृष्टिः। गृष्टिः नाम सकृत् प्रसूता। प्राणिषु सकृत् एकवारं वेदनादिकं विना या प्रसूता वर्तते गौः सा गोगृष्टिः इति उच्यते। गोधेनुः। धेनुः नाम नवप्रसूता। इदानीमेव सा प्रसूता वर्तते। धेनुश्चासौ गौश्च। एवं गोवशा। वशा नाम वन्ध्या। पुत्रोत्सवं कर्तुं न शक्यते वन्ध्या। वशा चासौ गौश्च गोवशा। वेहद् गर्भोपघातिनी। वेहच्चासौ गौश्च गोवेहत्। एवं गोबष्कैणी। बष्कैणी चासौ गौश्च। तरुणवत्सा। बष्कैणी इत्युक्ते तरुणवत्सा। कठप्रवक्ता। प्रवक्ता चासौ कठश्च अथवा प्रवक्ता चासौ कठी च कठप्रवक्ता। एवं श्रोत्रिया चासौ कठी च कठश्रोत्रियः अथवा कठश्चासौ प्रवक्ता च त्रजन्तः पुल्लिङ्गे। कठश्चासौ प्रवक्ता च अथवा प्रवक्ता चासौ कठश्च कठप्रवक्ता। श्रोत्रियश्चासौ कठश्च कठश्रोत्रियः।
कठश्चासौ अध्यापकश्च अथवा अध्यापकश्चासौ कठश्च कठाध्यापकः धूर्तश्चासौ कठश्च कठधूर्तः इति। अग्रे सूत्रं प्रशंसावचनैश्च। प्रशंसावचनैः च इति पदच्छेदः द्विपदं सूत्रं। प्रशंसावचनैः इति प्रशंसावचन इति शब्दस्य तृतीया विभक्ति बहुवचनं च इति अव्ययम्। प्रशंसायाः वचनं प्रशंसावचनं तैः प्रशंसावचनैः इति षष्ठी तत्पुरुषसमासः। अत्र वचनग्रहणं रूढिशब्दपरिग्रहार्थं। तेन ये यौगिकाः प्रशस्तरमणीयादयः विशेषवचनाः एवं शुचि मृद्वादयः ये च गौण्यावृत्त्या प्रशंसां गमयन्ति सिंहो माणवकः इत्यादयः ते सर्वेपि युधस्यन्ते। एते सर्वेपि शब्दाः न स्वीक्रियन्ते। पुनरेकवारं कथयामि। अत्र वचनग्रहणं रूढिपरिग्रहार्थं। रूढौ ये शब्दाः सन्ति तेषां तिरस्कारार्थं। तेन रूढौ ये शब्दाः सन्ति तेषां परिग्रहार्थं ग्रहणार्थं। ये यौगिकाः प्रशस्तरमणीयादयः शब्दाः सन्ति तेषाम् अग्रहणार्थं। रूढिशब्दानां ग्रहणार्थं यौगिकशब्दानाम् अग्रहणार्थं च वचन इति शब्दः। तेन सहसुपा विभाषा तत्पुरुषा इति अधिक्रियते। समानाधिकरणेन इति अधिक्रियते। पोटा युवति स्तोक इति सूत्रात् जातिः इति अनुवर्तते। एवञ्च रूढ्या प्रशंसावाचकैः जातिः प्राग्वत्। जातिः इति प्रथमान्तम् अनुवर्तते। अतः जातिवाचकस्य शब्दस्य उपसर्जनसंज्ञायां पूर्वनिपातः। रूढ्या प्रशंसावाचकैः जातिः प्राग्वत्। गोमतल्लिका गोमचर्चिका गोप्रकाण्डं गवोद्धः गोतल्लजः प्रशस्ता गौः इत्यर्थः। मतल्लिकादयः नियतलिङ्गाः न तु विशेषनिघ्नाः। मतल्लिकादयः नियतलिङ्गाः। एतेषां नियमेन लिङ्गानि सन्ति। विशेषनिघ्नाः न। अयं स्त्रीलिङ्गे एव वर्तते नपुंसकलिङ्गे एव वर्तते इति न। गोमतल्लिका इत्यत्र मतल्लिका च असौ गौश्च इति लौकिकविग्रहवाक्यं। प्रशंसावचनैः मतल्लिका इति प्रशंसावचनं तत् गौः गो इति जातिवाचकेन समस्यते। मतल्लिका सु गोसु इति अलौकिकविग्रहवाक्यं। मतल्लिका सु गोसु इति स्थिते प्रशंसावचनैश्च इति सूत्रेण अत्र समासः। समासे सुपो धातु प्रातिपदिकयोः इत्यनेन सुब्लुकि गोमतल्लिका मतल्लिका गो इति अस्ति। इदानीं जातिवाचकं जातिः इति अनुवर्तते। तत् प्रथमा विभक्त्यन्तेन अस्ति। तद्वाचकं पदं प्रकृते जातिवाचकं गो इति। अतः तस्य उपसर्जनसंज्ञायां पूर्वनिपाते गोमतल्लिका। कृत्तदित इति विशिष्टात् प्रातिपदिकसंज्ञायां सोवजस् इति सुप्रत्यये परवल्लिङ्गं द्वन्द्व तत्पुरुषयोः इति समासात् प्राक् परपदस्य लिङ्गं तदिदानीं विशिष्टात् भवति। तत् स्त्रीलिङ्गं। ततः हलिङ्गाभ्यो दीर्घात् इत्यनेन सुब्लुकि गोमतल्लिका इति। एवमेव गोमचर्चिका इत्यादयः शब्दाः द्रष्टव्याः। जातिः किं? जातिः इति नानुवर्तते चेत् प्रशंसावाचकं सुबन्तं जातिवाचकेन सुबन्तेन समानाधिकरणेन समस्यते इति सूत्रार्थः। तदानीं कुमारी मतल्लिका इत्यत्रापि मतल्लिका इति प्रशंसावाचकः शब्दः कुमारी इति समानाधिकरणेन सुबन्तेन शब्देन सह अत्रापि समासः स्यात्। तन्मा भवतु इत्येतदर्थं जातिः इति वक्तव्यं। जातिः इति उच्यते चेत् कुमारी इति अयं शब्दः न जातिविशेषः किन्तु वयोवाचकः अयं शब्दः। अतः जातित्वाभावात् अत्र समासः न भवति। समासः यदि स्यात् तदानीं कर्मधारयसमासः अत्र भवति। कर्मधारयसमासत्वात् पुम्मत्कर्मधारयजातीयदेशीयेषु इत्यनेन पुम्मद्भावे कुमारमतल्लिका इति स्यात्। अतः कुमारमतल्लिका इति रूपं स्यात्। अतः तन्मा भवतु इत्येतदर्थं जातिः इति वक्तव्यम् इति। जातिः इत्युक्ते अत्र पारिभाषिकं पदं स्वीक्रियते। आकृतिग्रहणा जातिः लिङ्गानां च न सर्ववात् सकृदाख्यातनिर्ग्राह्या गोत्रञ्च चरणे सह इति।
गृहकार्यं किं क्षेपे इति सूत्रे क्षेप इति पदस्य कः अर्थः? द्वितीयः प्रश्नः किं क्षेपे इति सूत्रस्य उदाहरणं किम्? तृतीयः प्रश्नः पोटायुवति इति सूत्रं प्रपूर्य उदाहरणानि लिखत। चतुर्थः प्रश्नः तत्पुरुषस्य कर्मधारयसंज्ञाविधायकं सूत्रं किम्? पंचमः प्रश्नः पुम्मत्कर्मधारय इति सूत्रेण किं विधीयते? षष्ठः प्रश्नः प्रशंसावचनैश्च इति सूत्रे वचनग्रहणस्य प्रयोजनं किम्? मुनित्रयं नमस्कृत्य तदुक्तैः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते।